सर्वज्ञत्व नित्यतृप्तत्वादिकम् अनर्थमेव स्यात्। तस्मात् ब्रह्मणोऽन्य एतादृशगुणः संहर्ता भवति इति पूर्वपक्षः। हाँ। सिद्धान्तस्तु ब्रह्मैव सर्वसंहर्तृत्वेन श्रूयते उतः चराचरग्रहणात्। अत्ताचराचि ये ब्रह्म व्यतिरिक्तस्य कस्यचित् संहारकर्तृत्वं स्यात् चेत् प्रपञ्च एकदेशे स्थितस्य प्रपञ्चन्यदेशस्य संहारकत्वे सति अशेषप्रपञ्चस्य संहारकत्वं न सिद्ध्यति। सिद्ध्यति वा? न सिद्ध्यते। तो विश्वोत्तीर्णः तर्हि प्रोक्तं यस्य अत्ता चराचरग्रहणात्। अत्ता आदित्यम् इत्यस्यापि अदभक्षणे इत्यस्मात् व्युत्पत्तिः क्रियते औपनिषदैः। जी। आदित्यम् अदलिरि भक्षणे इत्यनेन आदित्यम् इति पदं निष्पादितम्। तत्र नैरुक्तिकम् एव वै कश्चित् तत्र पाणिनीयरीत्या एवं मापि सिद्ध्येत तथापि अस्नाति अत्ति इति आदित्यम्। जी। सर्वान् संहारकत्वं संहारकत्वस्य ये अस्य भाष्ये अपि लिखितं। नमस्ते रुद्रमन्यव उतोतैकवे नमः। नमोस्तु नमस्ते रुद्रमन्यवे इति कृष्णयजुर्वेदीयानां पाठे लिखितं कि मन्यवे मन्युः इत्यस्य मङ्गलमूलत्वं। मन्युः क्रोधाविष्टः गुरून्नपि हिंसते तदैव क्रोधमूलत्वात्। तो नमस्ते रुद्रमन्यवे रुद्राय नमः इति रुद्रस्य तन्न भवितव्यं। तत्र नात्र रुद्रस्य अभ्यर्थनं। तत्र उक्तं मन्योः शिवस्य दुष्टानां खलनिग्रहाय एव आसादितस्य मन्योः और तद्वतः मन्यवै मन्योः नमस्कारः क्रियते। नो चेत् उभयता याते रुद्रशिवातनु अघोरा पापकाशी तया नस्तन्वा शिवातनु अघोरा घोरा तनुः मन्यु क्रुद्ध कोपना संहारः क्रियते। मृत्युपसेचन मिलित ब्रह्मक्षत्रोपलक्षितानि यथा भोजनादौ तत्र किं वर्तते ये अस्य किं नाम ये ओदनं सूपोदनम् इति मिलित्वा उपसेचनं किं भवति शाकं सब्जी जी। यद्वा उपसेचनं कष्यति भवति चटनी इत्यादिकं। घृतमेव आचार्य आद्यम् आद्यं घृतं घृतम् एवम् उपरिष्टाभृतभूतं दत्वा खादनीयम् इत्येव। हाँ जी। क्वचित् तु एवम् आदौ एव दातव्यम्। आद्यं नाम आदौ एव दातव्यम्। भुक्तशेषे घृतं दत्वा लक्ष्मीरुष्यते। सत्यम्। रुष्यते। मृत्युर्यस्योपसेचनं मिलित ब्रह्मक्षत्रोपलक्षितानि निखिलचिदचित् प्रपञ्च कवलभोक्तृतया श्रूयमाणः। कवलभोक्तृतया यथा चिदगनचन्द्रिकायां विश्वघस्मरी इति पदम् आगच्छति। घस्मरा घस्मरी वा तो एवं विश्वस्य मृत्युर्यस्योपसेचनं सर्वसंहारकत्वं मृत्योः संयोगेन भोजनादौ यथा घृतं सम्पृश्य घृतेन स्निग्धीकृत्य कवलादीनि अश्नीयन्ते एवम् एवं मृत्युं निमित्तीकृत्य यः ब्रह्मक्षत्रादीन् सर्वान् आत्मसात् कुरुते स भवति सः। सः अर्थात् अत एव सः। श्रूयमाणः परमेश्वरो अन्य वा इति परमेश्वरो अन्यो वा इति संशयः। तो तत्र केवलं संहारपक्षम् आदाय एकेनैव परमेश्वरेण तत्क्रियते यद्वा अपरः भवति संहारकारकः रुद्रः अनुग्रहकारकः परमशिवः यद्वा कश्चित् अस्य मन्त्रस्य मन्त्रार्थ एव अन्यथा ऊहनीयं परमकारुणिकस्य शिव सर्वानुग्रहकारकस्य सकलभक्षकत्वम् अनुचितम्। सर्वानुग्राहकारकः सर्वानुग्राहकः परमेश्वरः तद्विषये सर्वभक्षकत्वम् अनुचितम्। हिंसारूपं हि परप्राण विमोचनम्।
तत्र हिंसाप्रवृत्तेः क्रोध एव मूलाङ्कुरः। हिंसा भवति क्रोधात्, क्रोधात् क्रोधस्य च अमङ्गलगुणस्य मोह एव मूलः। अस्य सर्वसंहारनिदानस्य तम एव प्रवृत्ति अतस्तामसः सर्वसंगरता। तत् परमेश्वरे तामसी वृत्तिं व्यपनयतु वः तामसीं वृत्तिरीशः लिखति कालिदासः चित्रचन्द्रिकाया आदौ। तो तामसवृत्त्याः अपनेयत्वात् तद्युक्तस्य परमेश्वरस्य तत्र न भवति एवं निरूपणं प्रशस्तम्। तस्य सर्वसंहारनिदानस्य तम एव प्रवृत्तिः। तामसत्वं नाम आवृतज्ञानादिमत्वात् निष्प्रकाशकत्वम् और ज्ञानस्य अप्रकाश एव तमो गुणः। सर्वसंहर्तृब्रह्म इत्युक्ते तस्य नित्यशुद्धस्य मंगलाकरस्य निस्संसारकलङ्कस्य ज्ञानतमो मोह क्रोधादिका कामं क्रोधादिका अमङ्गलगुणसङ्कर प्रसक्तः। स्वरूपलक्षणतया निर्णीतं सर्वज्ञ सन्नित्यतृत्व आदि सर्वम् अनर्थकम् एव स्यात्। स्वरूपलक्षणा श्रूयताम्। अत्र आगमिकानां पाशुपतां श्रीकण्ठाचार्यमते स्वरूपलक्षणा तत्र सदादिविशिष्टत्वं न भवति। सत्यं ज्ञानमनन्तं ब्रह्म इति स्वरूपलक्षणा अत्र न भवति। अत्र सर्वज्ञत्व नित्यतृप्तिः अनादिबोधित्वं स्वातन्त्र्यं नित्यमलोपदृक्शक्तिधामता भवति स्वरूपलक्षणम्। तो एवं स्वरूप सर्वज्ञत्वादीनां वैयर्थ्यं स्यात् यदि सर्वज्ञत्वे सति अज्ञानं मोह इत्यादिभिः आच्छन्नः परमेश्वरः संहार परप्राणिहिंसनादो प्रवृत्तः तर्हि तस्य कीदृशं माङ्गल्यम्? कथं स्वरूपमणिः शिवं मणिः स्वरूपलक्षणया तस्मात् ब्रह्मणो अन्य एतादृशगुणाः संहरता भवति इति पूर्वः पक्षः। तो यह संहरता स ब्रह्म व्यतिरिक्तः कश्चित् भवितुम् अर्हति ब्रह्मणि एतेषां गुणानाम् अनुपपत्तेः। तस्मात् पठ्यते जी। अष्टत्रिंशत्तमः पृष्ठः। जी जी। सिद्धान्तस्तु ब्रह्मैव संहर्तृत्वेन श्रूयते कुतः चराचरग्रहणात् यदुक्तं निखिलचराचरप्रपञ्चभोक्तृत्वं युक्तम् इति तदेव ब्रह्मत्वे लक्षणं परिच्छिन्नशक्तेः जीवस्य सकलचराचरसंहरणसामर्थ्याभावात्। तस्मात् उपसंहर्त्रे महाग्रासाय वै नमः इति परमेश्वरस्य अथर्वशिरसि श्रूयते। सर्वसंहर्तृभावो न क्वचित् जीवस्य यैमा विश्वाभुवनानि जुह्वत इति ब्रह्मणो निजप्रकाशवह्नौ निखिलभुवनभव्यहौत्रित्वम् अवगम्यते। न चैवम् अस्ति जीवस्य सामर्थ्यं हव्यकोटिनिविष्टस्य। जीवः सविलासः जीवसृष्टेः जीवस्य च हव्यकूटौ निविष्टत्वम् हव्यकूटौ निवेशः। जी। स्वीतरम् अखिलं चराचरम् स्वेतरम् अखिलं चराचरं चिदचित् प्रपञ्चं संगृह्य स्वात्मनि स्वात्मनि संहृत्य यदा वर्तते परमेश्वरः तदा सर्वमिदं निरस्तचन्द्रसूर्यादिप्रकाशतया विध्वस्त रात्रिदिनादिकालविभागम् अपगतनामरूपविशेषतया स्थूलसूक्ष्मदेवमनुष्यादिव्यवहारशून्यं तमोमात्रं वर्तते। स एक एव परमेश्वरो निरङ्कुशप्रकाशः सर्वसाक्षी तदानीमपि परिशिष्यते। तथा हि श्रुतिः यदा तमः तन्न रात्रिर्न सन्न चा सच्छिव एक एव केवलः इति अत्र न सन्न चासत् इति सदसत्सतोः सद असतोः पशुपाशयोः न स्वरूपसत्ता निषिध्यते किन्तु नाम रूप
विभावात् हम स्थूलत्वं निषिध्यते। जी अत्र पूर्वपक्षः नित्यप्रकाशे शिवे परब्रह्मणि सति कथं तमोमयं जगत् इति चेत् न स्वप्रकाशस्य सर्वसाक्षिणः शिवस्य तत्र का हानिः। जी तमोमये तमोमयत्वे सति अपि स्वप्रकाशस्य परमेश्वरस्य का हानिः। तमस्य एका एव वृत्ति या सुषुप्ति साक्षिणी वृत्ति सा एव प्रलय साक्षिणी वृत्ति। या प्रलय उत्पत्तेः पूर्ववर्तिनी वृत्ति सृष्टेर् पूर्ववर्तिनी वृत्ति सा एव भवति जागृतावस्थायाः पूर्ववर्तिनी वृत्ति। तो सुषुप्ति प्रलय साक्षिणी या वृत्तिः वर्तते तस्याः कापि हानिर्न भवति। नित्यमलुप्त दृक्शक्तिधामतायाः तत्र बाधा परमेश्वरस्य नित्यमलुप्त दृक्शक्तिधामतायाः हानिर्न भवति इति श्रीकण्ठाचार्यस्य आशयः। जी ननु नित्य प्रकाशे शिवे परब्रह्मणि शिवार्गमणि दीपिका अध्ययस्यते। ये अन्तिमम् अस्माभिः किं पठितम् इति मनसि निधीयते। अनन्तरं शिवार्गमणि दीपिका अत्र जी अत्ताचराचरग्रहणात् इत्यस्य अत्ताचराचरग्रहणात् मीम् अत एव इति पदस्य पूर्वम् अनन्तीर्थमतं जातं चित्रार्थचन्द्रिकायाम् इतः सिंहो देवदत्त इत्यादौ इतः अग्रे पठ्यते। क्रौर्यादिविशेषाकार एव गौणवृत्तिनिमित्तं न तु द्रव्यत्वादि सामान्याकार इति लोके दृश्यते। पठ्यताम् कुत्र स्वामीचरणः अस्मम् चारुमां यवादये ये दिवाग्रसकवे अत्र अथ अत्ताधिकरणं सूर्य अत्ताचराचरणात् यस्य ब्रह्मचक्षत्रं च इति मन्त्रे ब्रह्मक्षत्रयोः षष्ठीनिर्दिष्टस्य यस्य ओदनत्वेन रूपणं कृतं स तयोर्भोक्ता इति तदोदनत्वरूपणबलात् प्रतीयते। यत्र रूपकं मात्रम् अत्र रूपकालङ्कारः भवति न वा। जी तद्रूपकमभेदोऽयम् उपमानोपमेय तद्रूपकं वेदोऽयम् उपमानोपमेयो यत्र ओः अभेदः भवति तद् उपानप्रमेययोः रूपकालङ्कारे उमानप्रमेययोः अभेदः भवति। जी अभेदः भवति अच्छा तो कश्चित् अन्यः अलङ्कारः भवति। यतु वेदेपि तथापि उपनिषदादौ अलङ्कारः न स्वीक्रियते। जी तत् रूपकम् एव देशभाषायां तु रूपकं वर्तते। कस्मिंश्चित् भुञ्जानं दृष्ट्वा यथा जनाः एवं परिकल्प्यन्ते स तु आत्मसात् कवलीकरोति भोजने स्थाल्यां पुरतः स्थितं भोजनं ओदनं और उपसेचनं तथा न कवलीकरोति। एवमेव परमेश्वरः प्रलयदशायां प्रलयकाले भूतभौतिकं प्रपञ्चं सर्वं स्वस्मिन् प्रविलापयति इत्येवस्य अर्थः। यस्योदनत्वेन रूपणं कृतम् अत्र उच्यते। निरूपणं न कृतं किन्तु रूपणं कृतं। जी तयोर्भोक्ता इति पठामि तदोदनत्वरूपबलात् तदोदनत्वरूपबलात् रूपणबलात् प्रतीयते। तत्र यदि ब्रह्मक्षत्रयोः ओदनशब्दस्य गौणवृत्तौ भोज्यत्वरूपः प्रसिद्धौदनवृत्तिविशेषाकारो निमित्तं स्यात् तदा तयोः प्रसिद्धौदनरीत्या आदिता व्याघ्रादिजीवः तद्भोक्ता भवेत्। यदि भोज्यत्वापेक्षया सामान्यरूपो भोग्यत्वाकारो निमित्तं भवेत् तदा स्त्रीभृत्यादिरूपेण तयोः उपभोक्ता जीवः तद्भोक्ता भवेत्। भवेत्। यस्य ब्रह्मचक्षत्रं च उभयभवदो ओदनः इति ओदनम् इति आलङ्कारिक
अलङ्कारिकतया यदि ओदनम् इति नाम भक्ष्यं स्यात् तर्हि परमेश्वरः व्याघ्रसिंहव्याघ्रादिरूपेण आगत्य तान् भक्षयति इति स्थितिः स्यात् इति भोज्यत्वापेक्षया सामान्यरूपो वयं तु उपरि आगतः निमित्तं भवेत् तदा स्त्रीभृत्यादिरूपेण तयोरुपभोक्ता जीवस्तदा जीवः तद्भोक्ता भवेत् जी स्पष्ट तत्र योजित जी स्वामी जी तत्र यद्यपि विशेषाकारस्य जी तत्र यद्यपि विशेषाकारस्य गौणवृत्तिनिमित्तत्वसम्भवे सामान्याकारस्तथात्वेन न परिगृह्यते अतएव सिंहो देवदत्त इत्यादौ क्रौर्यादिविशेषाकार एव गौणवृत्तिनिमित्तं न तु द्रव्यत्वादि सामान्याकार इति लोके दृश्यते। अतएव च पूर्वतन्त्रे उद्गात्री चमसमेकस्य श्रुतिसंयोगा इत्यधिकरणे त्रयितु होतुश्चमसः परब्रह्मणः प्रोद्गात्रीणां प्रयजमानस्य इति अध्वर्युप्रैषगतस्य उद्गात्रीपदस्य बहुवचनानुसारेण अजहल्लक्षणया बहुषु प्रवृत्तौ वक्तव्यायाम् उद्गात्री गणमात्रवृत्तिविशेषाकारः तन्निमित्तं न तु षोडशऋत्विक साधारण सामान्याकार इति निरूपितम्। तथापि अत्र विनाश्यत्व रूप सामान्याकार एव गौणवृत्तिनिमित्तम्। अतः संहर्तैव भोक्ता इति विशेषणमुखेन उपपादनपूर्वकं संहर्ता किं परमेश्वरः उत संकर्षण रुद्रादि रूप तमो गुणोपाधिको देवता विशेषो वा इति परमेश्वरस्य संहर्तृत्व संभव असंभवाभ्यां संशयं दर्शयति मृत्युपसेचन इति। अयमाशयः अस्मिन् मन्त्रे अन्यदपि रूपकं क्रियते। मृत्युः यस्य उपसेचनम् इति उपसेचनं नाम तदुच्यते ओदनो येन दधिपयः प्रभृतीनां तद्भोजनायोपसिच्यते दध्नोपस ये पयसोपस्का इत्यादि व्यवस्था पयसा पुते ओदनम् ये किं वर्तते पयसा ओदनं भुङ्क्ते हा? पयसा ओदनं भुङ्क्ते पयसा ओदनं भवति जी पयसा उपसिच्य इति अर्थः जी पठामि अग्रे स्वामी? हाँ पठ्य जी इति व्यवहारदर्शनात् ततश्च मृत्योः उपसेचनत्वरूपण बलात् ओदनत्वेन निरूपितयोः ब्रह्मक्षत्रयोः मिश्रणं प्रतीयते। तेन ब्रह्मक्षत्रयोः ओदनत्वेन रूपितयोः सत्ता संहर्ता अदनं संहारः संहार्यत्वरूपम् अद्यत्वम् ओदनशब्दस्य अदनम् इति एकस्य संहारेऽपि अर्थे भवति यथा कदनम् एतत् कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवी महासुरान् तत्र कदनम् इति पदं संहारे अर्थे वर्तते अदनम् अपि किं संहारे अर्थे क्वचित् कस्मिंश्चित् गणे धातुः भविष्यति जी अदलिरी भक्षणे इति धातुः प्रसिद्धं संहारार्थे अद धातुः न वर्तते अत्र तु वदनं संहारः एव लिखितं पत्यरिगा पण्डितः आसीत् अप्पय्यदीक्षितः अदनं संहारः अत्र कल्पद्रुमेऽपि स्वामिचरणः भक्षणं भोजनम् इति लिखितम् अदनं भक्षणम् अदलिरी भक्षणे अस्मिन् घस् आदेशः वर्तते घसलिरी आदेशे कृते सति जघास जी मुखतो अनुघासम् चरतः मुखतो अनुघासम् अदनं संहारः संहार्यत्व रूप मत्यत्व
संहार रूपम अद्यत्व मोदन शब्द से गौणवृत्तौ निमित्तमेतत् सर्वं लभते तत्र ओदन इत्यादीनां संहार स्वामिचरणः श्लोकम् आयाति अत्र उदाहरितं शब्दकल्पद्रुमे इंधनार्थम शुष्काणां द्रुमाणाम् अवपातनम् आत्मार्थं च क्रियारंभो निंदितान्नादनं तथा। निमित्तं न अदनं तथा जी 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 स्वामी जी, अदनं भक्षणं भक्षणं नहीं कस्मिंश्चित् तत् धातूनाम् अनेकार्थत्वात् और एकः वर्तते धातूनाम् अनेकार्थत्वात् द्वितीया युक्तिः वर्तते कस्मिंश्चित् भिन्नगणे अन्यत्र गणे अस्य अदलिरि इत्यस्य अद धातोः संहारपि अर्थः भवति। जी स्वामी जी, कदनम् इति तु संहारार्थे प्रसिद्धं जी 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 स्वामी जी, तत्र अदनम् अपि संहारार्थे अदनं कदनं तत्र संहारार्थे प्रयुज्यते। जी स्वामी जी। संहार्यत्वरूपम् अद्यत्वं मोदनशब्दस्य गौणवृत्तौ निमित्तम् इत्येतत् सर्वं लभ्यते। मृत्युरूपोपसेचनं उपसेचन मिश्रणस्य संहार रूप एव हि अदने उपयोगः न खादन रूपे नापि उपभोग रूपे। उपपरितः जी शब्द प्रवृत्ति लक्षणं भवति जी स्वामी दधि घृत और किं भवति दध्ना उपसिज्य भुङ्क्ते पयसु उपसिज्य भुङ्क्ते घृतं वा यथा रामचन्द्रशर्माभागः घृतादिभ्यः उपसिच्य भुङ्क्ते तत्र श्लक्षणं भवति श्लक्षणत्वे तस्य तत्र भक्षणे सौविध्यं भवति एवमेव मृत्युः यतोहि यत्र धर्माचार्यः कः खलु उपदेष्टा आचार्य मृत्युः यमः ताठकानाम् आचार्यः मृत्युर्भवति और नचिकेता भवति शिष्यः तो एतत् सर्वं मृत्युना यमेन नचिकेतसे उपदिश्यते नचिकेताय उपदिश्यते तो तत्र संहारादि रूपकम् उपन्यस्य मृत्युर्यस्योपसेचनं ब्रह्मक्षत्र च अर्थात् सर्वं प्राणिजातं यमेन संह्रियते मृत्युः तत्र संहार अर्थात् अदनक्रियायां सौविध्याय एव मृत्योः तत्र उपसेचनत्वेन संयोगः भवति यथा पयसा दधना ओदनादीनि श्लक्षणं भवन्ति भक्षणे इदं सौविध्यं भवति जी तेन ब्रह्मक्षत्रियोरोदनत्वेन रूपितयोः अत्ता संहर्ता न ये को आसीत् न खादनरूपे नापि उपयोगरूपे तत्र उपसेचनं स्वातन्त्र्येण न कोऽपि खादति तत् दधिः केवलं क्वचित् ये विवाहसंस्कारादौ दधिप्राशनं भवति अपरः यज्ञादौ दुरुक्तिः यदानीं ये दुरुक्तिः अर्थात् तत्र वाचां यत्र किं भवति वाग्यमलोपे सति वैष्णवं मन्त्रमुदीरये इति एकः तत्र एकं प्रायश्चित्तम् अपरं वर्तते दधिक्रामणोकारिशम् इति मन्त्रेण दधिम् अश्लीयात् ये यज्ञादादौ यदि कदाचित् वाचां संयमः भीति अश्लीलसम्भाषणे दधिप्राशनं भवति दधिक्रामणो अकारिशम् इति मन्त्रेण दधिम् अश्लीयात् तो स्वातन्त्र्येण दध्यादीनां क्वचित् भक्षणं न विधीयते जी अत एव तत्र मृत्योः संहारकृत्य सौकर्याय मृत्युर्यस्योपसेचनम् इति पदं प्रयुक्तम् उपनिषदे जी शब्दप्रवृत्तिनिमित्तसन्देहे च संदेहे च समभिव्याहृत पदान्तरार्थ सामर्थ्योपस्थित प्रवृत्ति निमित्त सत्वे तदेव ग्राह्यं न पुरुष बुद्धि कल्पनीयम् अन्यत् बतएव इमां स्पृष्टोद्गायेद इमां हि विश्वा भूतानि उपजीवन्ति इति वाक्ये इमाम इति सर्वनाम्नः सर्वभूतोपजीव्यत्वलिङ्गोपस्थितं
पृथिवी त्वं प्रवृत्तिनिमित्तं गृह्यते न तु अन्य औदू औदुम्बरीत्वादिकम् जी औदुम्बरित्वादिकम् तच्च संहाररूपं मदनं न केवलं ब्रह्मक्षत्रयोः एव अत्र विवक्षितं किन्तु तदुपलक्षितस्य सर्वस्यापि चराचरस्य इत्यपि मृत्योः उपसेचनत्वरूपणात् एव अवगम्यते यथा हि उपसेचनम् ओदनात् ओदनात् अनु ननु अदनोपयोगितया अदनयोः जी ओदनादनयोः उपयोगितया स्वयं तथैवाद्यमानं च भवति इति मृत्योः उपसेचनरूपणबलात् प्रतीयमानस्य मृत्युना सह तत्संसृष्टसंहारस्य प्रलय एव भावात् प्रलये सर्वस्य चराचरस्य संहारप्रसिद्धे प्रसिद्धे तस्मात् सकलप्रपञ्चसंहर्तैव अनेन मन्त्रेण प्रतिपाद्यत इति अत्र संशयप्रदर्शकवाक्येन पूर्वाधिकरणसङ्गतिः इत्थं सूचिता अनेन मन्त्रेण प्रतिपाद्यत अर्थात् यस्य उपसेचनं यस्य इत्यादि सर्वनाम्ना संहर्ता एव अत्र प्रतिपादितं न तु परब्रह्मणः तत्र यदा आगमिकानां मते अक्रमत्वात् संहारातीतत्वात् विश्वोत्तीर्णत्वात् तत्र केवलं संहारकृत्यावच्छिन्न परब्रह्मणः एव संहारकत्वम् अत्र अभिप्रेतम् त्रिमूर्ति उत्तीर्णं परमशिवाख्यं परं ब्रह्म सकलवेदान्तप्रतिपाद्यम् इति निर्णयितुं प्रवृत्तम् इदं शास्त्रम् बहलरसे विश्वोत्पत्तौ भवाय नमः आय नमो नमः जनसुखकृते सप्तोद्रिक्तौ मृडाय गणाय नमो नमः तत्संहारे तत्संहारे तो जनसुखकृते और मृडाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः और प्रमहपदे निस्त्रैगुण्ये भवाय शिवाय नमः प्रबलतमसे तत् प्रमहसि पदे स्त्रीगो त्रै ये प्रमहसि पदम् एव अत्र त्रिमूर्ति उत्तीर्णं पदम् इति उक्तम् अनेन अप्पय्यदीक्षिते त्रिमूर्ति उत्तीर्णं परमशिवाख्यं परं ब्रह्म सकलवेदान्तप्रतिपाद्यम् इति निर्णयितुं प्रवृत्तम् इदं शास्त्रम् अर्थात् ब्रह्मसूत्रम् केचित् त्रयाणां ब्रह्म विष्णुरुद्राणाम् अन्यतम एव परं ब्रह्म न तदुत्तीर्णं तत्त्वान्तरमस्ति इति मन्यन्ते अत्र केचित् त्रयाणां ब्रह्मशूद्राणाम् अन्यतम एव परं ब्रह्म त्रिसृषु अन्यतम तत्र अन्यतमः नाम यदानीं संहारकृत्य प्राधान्येन भवति तदानीं त्रिमूर्ति उत्तीर्णं भवति ब्रह्म हिरण्यगर्भः यदानीं भवति स्थितिकृत्य प्राधान्येन प्रवृत्तिः तदानीं त्रिसृषु एव विष्णोरेव प्राधान्यं यदानीं संहारकृत्यस्य प्राधान्येन प्रवृत्तिर्भवति तदानीं शिव एव प्रधानम् इति केषाञ्चित् अत्र बहु भेदः वर्तते केषाञ्चित् मते सर्वमहाभागा माया संख्या तुरीयम् इति कृते तुरीयपदं चतुर्थं मायया एव भवति वस्तुतः न तेषां संहारपञ्चीकरणम् अपि येषां भिन्नम् एव अकारो उकारे उकारम् मकारे मकारो अहमेव आत्मा चिदात्मकः की का कर रहे क्या हम विचित्रयाणाम् अच्छा तत्प्रबोधनाय परब्रह्मणो हिरण्यगर्भातिरिक्तत्वं तस्य हिरण्यगर्भस्य शेषशेषि भावप्रदर्शनेन पूर्वपादे हिरण्यगर्भाधिकरणे समर्थितम् ठीक है सर पूर्वाधिकरणे नारायणस्य उपास्योपासकभावप्रदर्शने उपासकभावप्रदर्शनेनैव संहार रुद्रातिरिक्तम् अनेन अधिकरणेन प्रदर्शयत इति यद्यपि अस्मिन् अधिकरणे परब्रह्मणः संहाररुद्रस्य उपास्योपासकभावादीर् न प्रदर्श्यति तथापि तयोर्भेदं सिद्धं कृत्वा
यस्य ब्रह्मचैति संहार रुद्रपरत्वेन पूर्वपक्षस्य निरासार्थः परब्रह्मत्वेन सिद्धान्तः प्रदर्श्यत इत्येन तयोर्भेदावगति सिद्धिः। अतः पक्षद्वये एकः पूर्वपक्षस्तु भवति परब्रह्म एव त्रिमूर्त्युत्तीर्णः और उत्तरपक्षः भवति त्रिसु एव कश्चित् अन्यतमः। चतुर्थः पक्षः भवति यत् एतावता यत् प्रतिपादितं तत् किं तत् त्रिमूर्तिषु एव कस्यचित् अन्यतमस्य प्राधान्यत्वेन तत्र पूर्वार्धे ब्रह्मणः हिरण्यगर्भरूपेण और तत्र मध्ये नारायणस्य प्रामुख्येन अन्ते इदानीं संहार तत्रत्ताचराचरग्रहणात् इत्यनेन समेद एवं पक्षत्रये उपस्थिते श्वः तत्र पक्षतो व्यावर्तनादिभिः पक्षेतरव्यावर्तनेन स्वमतस्थापनं भविष्यति। अस्य विचारः श्वः भविष्यति। जी स्वामी जी। निर्विवाद उपधान शब्दवत् कर्मसा त्वयि पुटत्रयी स्थिता। निर्विवाद अत्र टीकाकर्तुः निर्विबोध इति ये अस्य पदं स्वीकृतं। निर्विबोधः विबोधः यङ्लुङन्तं वर्तते। बुबोधः निर्बुबोध पौनः पुण्येन बोध बुबोधः। तस्मिन् एकं वाक्यम् एकः श्लोकः वर्तते। काव्योपापठितैः किमल्पविदुषैः अभ्यस्यमानैः पुनः किन्तैर्व्याकरणैर्विभो बुधिषया तत्र बो बुधिषा बुबोध इति मन्ये अत्र ये सकृद्ज्ञातोऽयम् आत्मा इत्यस्य बीजम् अत्र निहितम्। यतोहि टीकाकारेण निर्विबाध इति बाधः निर्विबाधः तत्र बकार इति बाधः निर्विबाधः निर्विबाध शब्दवत् उपदान शब्दवत् आन्तर्विमर्शः अत्र वर्तते। अतएव ईदृग एतद्दिति ईदृग एतद्दिति च तत्तथेति इति वा यः आन्तरः विमर्शः तत् अत्र न सुसङ्गतं। यतोहि सा पुटत्वयि मात्रमानमेय व्यवहारः त्वयि एव अन्तर्भूतम् इति यावत् अस्माभिः ह्यः अधीतमासीत्। लोके प्रमया प्रमेयेण व्यवहारं निर्वाह्य पर्यन्ते प्रमातरि सर्वं निक्षिप्य जनाः सुखमासते। यथोक्तं महाधमञ्जरी परिमले पुरुषश्च उत्तमावधिः करोषि करोति इत्यादौ अपि करोषि युष्मद् तत्र सम्बुध्यन्तं करोति इति बिब् मिब् न करोषि इति करोषि इति किं वर्तते? करोषि करोषि करोति इति मिब् करोति इति टिप् करोषि इति मिब् वस् करोति इति विवस् इट् करोषि इति इट् करोति इत्यादौ अपि करोमि इत्यस्यैव पारमार्थ्यत्वात्। पारमञ्जर्यां पुरुषस्युत्तमावधिः उत्तमः पुरुषस्यन्नः अन्यः किम् उत्तमः पुरुषश्चान्यः यो लोकत्रयमाविश्य विभर्तिव्य ईश्वरः एवं वर्तते। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षरमेव च क्षरस्सर्वाणि अक्षर एव च क्षरस्सर्वाणि भूतानि कूटस्थो अक्षरम्। द्वाविमौ पुरुषौ तत्र पुरुषः उत्तमः तस्मात् क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च किं वर्तते शिवमणि अतोऽस्मि लोके वेदे च पतितः पुरुषोत्तम। तो करोषि इड करोति टिप और करोमि मिब
तो करोषि करोति करोमि तत्र करोमि इत्यस्यैव प्राधान्यम्। करोषि इति विजानाति, करोति इत्यभिजानाति, करोमि इत्यभिजानाति। अतो करोमि इति आत्मनेपदं बिब् इत्यन्तस्य एव तत्र पारमार्थिकत्वम्। सर्वमपि क्रिया कदम्बकम् अहं भावानुप्रविष्टत एव पर्यवस्यति। ज्ञानं तु अहं भावसृष्टमेव कार्यताम् उद्घोषयति इत्यत्र न सन्देहः अवसरः। ज्ञानं कृत अहं भाव अश्लिष्टमेव कृतकार्यताम् उद्घोषयति इत्यत्र न सन्देहः। किमपि स्वयं न भवति, करोमि इति कस्यचित् कर्तृत्वे सति एव भवति कर्म। तत्र अन्येषाम् असौ करोति, चैत्रः तण्डुलान् पचति, चैत्रः मैत्राय तण्डुलान् पचति, त्वं चैत्राय तण्डुलान् पचसि इत्यत्र पचसि पचसि तण्डुलान् चैत्राय तण्डुलान् पचसि पचसि पच इत्यस्य अत्र किं रूपं स्यात्? पचामि पचति मध्यम पुरुषे हाँ पचसि इत्येव भवति। पचस्य। ज्ञानं तु अहं भाव अश्लिष्टमेव कृतकार्यताम् उद्घोषयति इत्यत्र सन्देहः। अतएव पूजारहस्ये औदासीन्यप्रहाणेन तदोन्मुख्यं महेशितुः यदिदं स्यात् जगत् सर्वम् इत्यस्मिन् किन्नु युक्तिभिः। परमेषु औदासीन्यप्रहाणेन यदोन्मुख्यं महेशितुः तद् स्यात् जगत् सर्वम्। औदासीन्यं तत्र प्रपञ्चोत्तीर्णत्वम् अध्वातीतः यथा शिवः भवति तदानीं सुसंविदाकारतया अवस्थितस्य स्थितिः भवति औदासीन्य। प्रपञ्च अपेक्षेण प्रपञ्च अनपेक्षेण नैरपेक्षेण स्थितिर्भवति औदासीन्य। तं त्यक्त्वा यदि प्रपञ्चोन्मुख्यं महेशितुर्भवति तदिदं स्यात् जगत् सर्वम्। इदानीं बहिर्मुखतया सर्वं ममायं विभवः इत्येवं परिजानतः औन्मुख्येन इदानीं औन्मुख्येन नाम प्रसरोन्मुख्येन किञ्चित् अतिरिक्तदन्ता स्पदत्वेन परमेश्वरस्य महेशितुः इदानीं स्थितिर्भवति तदानीं स्यात् जगत् सर्वम् इत्यस्मिन् किं नु युक्तिभिः। अत्र युक्तीनां कः प्रवेशः युक्तेः तत्र युक्त्यादीनां केवलं बुद्धिपरिमितत्वात् बुद्धितत्त्वपरिमितत्वात् तत्र केवलं प्रतिभिज्ञेये विषये बुद्ध्यातीते विषये युक्तीनां बुद्धि सन्निविष्टानां युक्तीनां किं प्रयोजनम्। अयमाशयः परमप्रमातृरूप परमास्वात्मपरमेश्वरस्य यः सर्वजनात्मव्यापारं प्रत्युन्मुखता यश्च निष्क्रियत्वोन्मुख्यपरित्यागः सैव जगत् सृष्टिः। तत्र च इदं भावप्राचुर्येण अनुभूयमानस्य वेदव्यवहारस्य सर्वप्राणिः संवेदनस्वभावे अहमि प्रलय एव। शब्दान्तरेण आदर्शे यथा स्वीयनेत्रगोलकविनिःसृततेजपुञ्ज एव आदर्शोन्मुखं गत्वा पुनस्ततः परावृत्य स्वीयनेत्रे समागत्य प्रतिबिम्बगतं स्वमुखं प्रत्यावेदयति। ये अनेन मधुसूदनस्वामिना अपि ये प्रयोगः दर्शितं शर्मामाभाग यदा अंतःकरण उपहिता वृत्तिः चक्षुरादिद्वारेण निर्गत्य व्याप्यान् घटादीन् व्याप्नुवती सती सौरालोकादिवत् झटिति संकोच विकासम् आपनोति आपद्यते। एवमेव तत्र घटस्य अज्ञानाकारम् आवरणं भङ्क्त्वा घटेन ऐक्यं प्राप्य तेन भवति अयं घटः इति प्रमा। तो अत्र यदि घटस्थाने प्रतिबिम्बः दर्पणं स्यात्
तो दर्पणे तत्र गत्वा दर्पणे प्रतिबिम्बेन ऐक्यं प्राप्ता सा एव वृत्तिः यदानीं पुनः दर्पणात् प्रत्यागता नेत्रगोलके प्रविश्य आदर्शोन्मुखं गत्वा पुनस्तत् नेत्र स्वीयनेत्रगोले नेत्रे समागत्य प्रतिबिम्बितं स्वमुखं प्रत्यावेदयति। एष प्रत्यावर्तनेनैव तत्र स्तमुखस्य दर्शनं भवति। मार्गमूलीकारेण प्रोक्तं तत्र सा निर्मलम् अपि दर्पणं यस्मिन् प्रतिबिम्बते सा चितिः कियन् निर्मला। पुनस्तत् ततः परावृत्य स्वीयनेत्र च आदर्शावलोकनादिन्यायात् अस्मत्शब्दार्थ एव युष्मत् तद एतद् इत्यादि अर्थतया अवभासते। ईदृग् एतत् तत्तथा इति त्रिप्रकाराः अत्र भवति प्रतीतयः। तथा चैत्रोक्तौ चैत्रः प्रणमति इत्यादिवद् अहंभाव एव व्यवधानाश्रयेण प्रथमपुरुषतया प्रतीयत इति अहंता एव सर्वात्मत् तत्त्वम्। अहमः तत्र अहंतायाः एव सर्वात्मत् तत्त्वम्। मुख्यतस्तत्र तृतीयेभ्यः विरूपाक्षपञ्चाशिकायाम् अन्यत्र च शैवागमेषु अहंतायाः तृतीयेभ्यः विलक्षणत्वम् एव तावत् प्रतिपाद्यते। किन्तु तत्र सम्प्रदायभेदेन अहंता एव सर्वात्मत्वम् तदुक्तम् अस्तिशेषा क्रिया सर्वा कर्तृशेषं च कारकम् एकशेषं च वचनं पुरुषश्च उत्तमावधिः। अहंता किं नाम अहंता ज्ञानमेव। ज्ञानं नाम अहंता भावभावसनात्मा सर्वप्राणिनां ससंवेदनसिद्धस्वभावः अहंता। क्रिया च करचरणाद् अनुबन्धिनी सर्वसाक्षात्कारयोग्या स्फूर्तिः। ज्ञानक्रिया इच्छा ज्ञानक्रियाणां सर्वोऽपि सुवर्णात्मकप्रयासविलासः प्रमात्रविश्रान्तता तया एव स्वाभाविकत्वं प्रतिपद्यते। तत्र प्रवासव्यापारेण मेयानुबद्धं ज्ञानं प्रमात्रे समावीत्य अद्य केचन जनाः न सम्प्राप्ताः। प्रयोजनं तु प्रमात्रपरितोष इति प्रथयितुं दर्शनेषु परार्थानुमानं परप्रतिपत्तये प्रयुज्यत इति तत्र प्रतिज्ञाहेतुदाहरणोपनयत तत्र परार्थानुमाने अपि तत्र परार्थानुमाने परप्रतिपत्त्यर्थम् एव परार्थानुमानं भवति। प्रतिज्ञाहेतुदाहरणोपनय निगमानि पञ्चावयवानि समवेक्षन्ते। निगमनप्रयोजनम् अबाधितम् इदं ज्ञानं तत्तथा इति। प्रवाश्रितं ज्ञानं निगमनप्रयोजनम् अबाधितम्। प्रमोन्नीतज्ञानस्य तत्तथा इति निगमनं केन क्रियेत इति विमर्श आन्तरः। अन्तरं ज्ञानं अन्तः विमर्शः प्रत्यवमर्शः अपि ईदृशम् एव ज्ञानं भवति। तत्र त्रि-अवयव ज्ञानसदृश अनुमानसदृशं भवति। निगमनप्रयोजनम् अबाधितम् इदं ज्ञानं तत्र ज्ञानम् इति अत्र पदं समीचीनम् अनुमानं वा पदं समीचीनम्। प्रतिज्ञा हेतु उदाहरण उपनय निगमनपूर्वकं यद् अनुमीयते तद् भवति ज्ञानम्। अत्र किञ्चित् कश्चित् सम्प्रदायभेदेन यद्वा अत्र ज्ञानं इति पदम् अत्र समीचीनं न प्रदीयते। नो चेत् तस्यैव प्रत्यवमर्श इति नाम स्यात्। स्वार्थप्रमाणम् एव विमर्शः किं न स्यात्। यथा अनुग्रोधबीजे शक्त्यात्मको महाद्रुमो अधिष्ठते तदैव हृदयापरपर्याय विमर्शकौ शक्तः चराचरं विश्वम् आभ्यन्तररूपेण विराजते। तद् केन उक्तं हृदयं शक्तिपर्याय इति चेत् हृदयं परमेशितुः अन्यत्रापि हृदयं यत्पदं प्राप्यते तत् शक्तिरेव हृदयम् इति केन प्रोक्तं वादिना आशङ्क्यते इति चेत्
भट्टोत्पलेन सा स्फुरत्ता महासत्ता देशकाला विशेषिणी सैषा सारतया प्रोक्तम हृदय परिवि सा सत्ता स्फुरत्ता और सर्वत्र स्त्रीलिंग चाप डाप टाप इति प्रत्यय व्यवहारेण सा शक्तिरेव परमेष्ठिनः हृदयम् इति सारतया प्रोक्ता तदेवम् अंतर्विमर्श रूपा पराचितिरेव चमत्कार पर्या अवरपर्याया प्रतीतिः सा च अप्रतिहत गतिः इति सर्वत्रैव चकास्ते मातरि माने मेये च उपधान शब्द उपधानम् इति निर्विबोधो निर्विबाधो वा उपधीयते अस्मिन् सर्वम् आब्रह्मस्तंभ पर्यन्तम् इति उपधानम् आश्रयः अथवा उपधीयते अनेन इति उपधानम् मानव उपधीयते यत् तद उपधानम् मेयम् चराचराश्रय भूतायां परा चितरूप विमर्शशक्तौ आश्रयं प्रयुज्य यथा व्यर्थता लाभो भवति तथैव मात्रमेन मायादि त्रिपुटी प्रयोगो अत्र व्यर्थ एव कथं व्यर्थः यतो हि सर्वं त्वय्येव निहिता विद्यते त्वत्तः एव मानस्य मेयत्वं त्वत्त एव मेयस्य मेयत्वं तत्त एव प्रमातुः प्रमातृत्वं तु धृतयानां त्वयि अवस्थित्या तेषां त्रिपुटी प्रयोगः अपि व्यर्थ एव मात्रमान मेयति स्थाने उत्तम यदि पुरुष प्रथम पुरुषः उत्तम पुरुषः और अन्य पुरुष इति व्यवहारः क्रियते चेत् तो तर्हि विरूपाक्ष पंचाशिका वचनात् पुरुषस्य अर्थात भगवत्या एव तृतयेभ्यो विलक्षणत्वम् और त्रिसृषु एव विद्यमानत्वं सिद्ध्यते अतस्त्रिपुटया कस्यापि अपूर्वस्य वाग्वैदग्धस्य सिद्धिर्नैवात्र भवति इति प्रतिक्षणम् अविश्रान्ता कल्पनाशती मुहुत्त्रलोक्यं कल्पयन्ति त्रैलोक्यं कल्पयति त्रैलोक्यम् अत्र मन्ये प्रमिति प्रमाण प्रमेय इति पर्यायः निर्विकल्पा सदा सृष्टिविनोदिनी सदा सिद्धसुखासिनी सदा त्रिवहार संहारं कुर्वती सदा इति पदेन तर्हि अस्माभिः तत्र उच्यते सततं पंचकृत्य पर विधायिनी ओम नमः शिवाय सततं पंचकृत्य विधायिने तो सातत्यम् इत्यस्य पंचकृत्य विधातृत्वेन अन्वयः अपि सुसंगतः सदा सृष्टि विनोदिनी सदा स्थिति सुखासिनी सदा त्रिभुवन संहार कुर्वती प्रसरत दृग क्रिया शक्ति रूपा सर्वसः परमात्मकरणी परमात्मीकरणोद्यता आत्मानं चापि परीकरणलक्षाः एकीकृत्य द्वयस्य विभाजन रूप न्यगभाव भावन प्रवण एकीकृत्यस्य द्वयस्य एकीकृत्य प्रमातरि प्रमात्र निष्ठया अवस्थितस्य प्रमेय प्रमाणयोः न्यगभाव प्रमातरि निष्ठिताः यंत्र विग्रह इत्यादौ शक्ति शरीरे दूती शरीरे यंत्रे गुरु शरीरे कुल स्वशरीरे कुल कुलयागे तत्र प्रोक्तं स्थितिर्भवति तत्र मेयत्वेन स्थिताः इदानीं प्रमात्र प्रमेय द्वयोरन्यगभावः भवति यत्र प्रमाण चिन्मात्रतया अवस्थितस्य तत्र अपरप्रमायाः न्यगभावः अपरप्रमेयस्य न्यगभावः शून्याधस्तनीयानां न्यगभावः एवं कृते सति द्वयस्य विभजनरूप न्यगभावन प्रवण अंतर अभिलापात्मक शब्दन स्वभावः नादबिंदु भयभावाधिष्ठिता नादात्मनापि अवस्थिता बिंदुभावापि अधिष्ठिता स्वरसोदित परावाक् स्वरूपा शिवस्य परमेष्ठिनः संहार शक्ति प्राप्ति निधियेन हृदयभूता सा कायी शक्तिः त्रिपुटीं कबलीकृत्य एव तिष्ठन्ति न स्वप्रकाशतां व्यभिचरति इति मात्रमेन मानादिकल्पनया नास्या वैभवं मातुं परिच्छेतुं वा शक्यता इति अलं विस्तरेण इदानीं पूर्वोक्त प्रघट्टनेन अस्य महादेव्या हृदये बीजतया स्थितस्य चराचरस्य अभ्यन्तरत्वं यत् प्रतिपादितं तस्यैव बाह्यतया प्रकाशं तन्मायया इति विनेयान् प्रबोधयति ये सर्वत्र अत्र दीक्षितानाम् एव बोधगम्योऽयं विषयः
स्वरूपप्रकाशन प्रयासाभिव्यञ्जनमुखेन मातुः ऐश्वर्यं प्रत्यभिज्ञापयितुं स्तौति माययान्तरमपि स्थितं जगत् ययान्तरमपि स्थितं जगत् वर्तमानमवभाति बाह्यवत् वर्तमानमवभाति बाह्यवत् भूतभावियुगलं यथा पुरम् भूतभावियुगलं यथा पुरं विद्ययां तव वृत्तिरूपया विद्ययाम्ब तव वृत्तिरूपया। तत्र प्रोक्तं दक्षिणामूर्तिस्तरे मायया विश्वं दर्पण दृश्यमान नगरी तुल्यं तुल्यं नाम तत्र वस्तुतः दर्पणे स्थित दर्पण बिंबवत् प्रतिबिंबवत् एव स्थितिः नास्ति दर्पणवत् माया विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं किमपि निजान्तर या बहिर्योद्भूतं यथा मायया बहिरिवोद्भूतम् अन्तः अपि इवकारेण माया इवकारेण तत्र अन्तः स्थितैव और बाह्य स्थितै बाह्यवत् और अंतरम अपि स्थितं जगत् वर्तमानम् अवभाति तो एवं मायया अंतरमपि स्थितं जगत् बाह्यवत् वर्तमानं बहिर्भूतम् अवभासते भूतभावियुगलं यथा पुरं भूतं तथैव वर्तमानरूपे वर्तमानम् अपि बाह्यवत् भूतभावियुगलं यथा पुरं विद्यया तव वृत्तिरूपया तव वृत्तिरूपया विद्यया हे अम्ब जगत् वर्तमानम् अवभाति अर्थात् अत्र ये प्रोक्तम् एकं सूत्रम् अपि वर्तते हेयं दुःखमनागतं सूत्रं वर्तते भूत भविष्यत् वर्तमान इति वर्तमाने भूतम् अपि वर्तते और भावी अपि वर्तते भूत भावी युगलं वर्तमाने अवभाति बाह्यवत् अवभाति तत्कथं भवति तव वृत्तिरूपया तव वृत्तिरूप विद्यया अवभाति यदि एनं कंठस्थं करिष्यति जी भवि भट्टजी जी स्वामी चरणों ज्योतिषशास्त्रं सफलं भविष्यति एकः छात्रः अत्र आगतः स तेन बहु ज्योतिषम् अधीतं किन्तु तस्य किमपि साफल्यं न भवति अस्य श्लोकस्य स्वामी चरणं हाँ अस्यैव श्लोकस्य यथा इंद्रियां वर्धते जेनेदं भूतं भवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्थायते सप्तभूता तन्मे मनश्शिव संकल्पमस्तु अस्य अनुष्ठानम् अस्य विचारमननेन अपि त्रैकालिक ज्ञानं स्फुरति जी स्वामी जी परात्रिशिकायां वर्तते जी अतीतानागतानर्थान् पृष्टः कथयत्यसो यद् अपृष्टः पृष्ठः द्विविधः विच्छेदः भवति अतीतानागतानर्थान् पृष्ठः कथयत्यसौ तो एवं त्रिकालाभिज्ञता अनेन जायते तत्त्रिकालाभिज्ञता कथं जायते यतो हि दर्पणनगरवत् भूतभविष्य भूतभावी इत्यनयोः वर्तमानात् बहिर्भूतं तव विद्यात्मिकया वृत्त्या यदानीम् एषां मोहः भवति तदानीं योगी साधकः वा त्रिकालाभिज्ञः जायते अच्छा यद्येतावता विरमिष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विदायिने चिदानंद स्वात्मा परमार्थावपरासि प्रणम्य नमो नारायण Advocaat, आपका वाचते